स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ऋक्कादशवामरुतः प्रश्नीमातरः सुहन्यावानो विदते भुजगमयाः अग्निजिह्वा सूरचक्षसो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयामदेवा भद्रं गणाधिपतये नमः लक्ष्मीनारायणाभ्यां ओम उमामहेश्वराभ्यां ओम शची पुरंदराभ्यां वाणी हिरण्यगर्भाभ्यां इष्टदेवताभ्यो देवताभ्यो ग्राम देवताभ्यो स्थान देवताभ्यो क्षेत्रदेवताभ्यो वासुदेवताभ्यो सर्वेभ्यो देवेभ्यो सर्वाभ्यो देवीभ्यो ओम भावभावीश्वराय ओम हिरणी सूर्याय ओम सिद्धि बुद्धि सहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः कलौ संयुज्य भगवान् गणपतिं ध्यायेत सुमुखस्य श्रीगजन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये इति प्रार्थसिद्ध्यर्थं